यज्ञोपवीते बृहस्पति जयन्ते भगवते श्री सत्यनारायणाय नमः। देखियो ई भगवान के कचौड़ी एना का दुनू साइड से दऽ देबनि, कचौड़ी खाली झपाइ नहि, भगवान झपाइत नहि। ठीक छै, हे लिअ पकड़ू, कनि जल छीट दियौ। ओम इदं रक्तवस्त्रं बृहस्पति देवतां भगवते श्री सत्यनारायणाय नमः। जल लिअ। ओम भगवते श्री सत्यनारायणाय नमः। जल लिअ। एते जपतिला भगवते श्री हे लिअ जल। कहू ओम, हे देखियौ ओहिमे चूड़ा छै, दही छै। कहू ओम स्वस्तित दधि चित्तान्यान भगवते श्री सत्यनारायणाय नमः। इदमाचमन्यम कही इदमा भगवते श्री सत्यनारायण। हैया लिअ, हैया लिअ, हैया कतऽ छै एखन ने चूड़ा हेबे ओतै, ओहिठाम पढ़ू। ओम कदली गुड़ समिश्रम अपुंग नैवेद्यम भगवते श्री सत्यनारायणाय नमः। हे जल इदमाचमन्यम भगवते श्री सत्यनारायण। कनिए के फूल ले, कनिए कनिए का एक टा के कनिए कनिए के फूल तीन बेर लेबऽ पड़त। हाँ करू। ओम लाइन किया कटा देलियै? ओम नृसिंहम इमरजेंसी लाइट नहीं है, इमरजेंसी लाइट। वरदायकम गुणत्रयम गुणातीतम गोविंदम। पठेलियै एगो बॉल आनि लै सेहो अपना लग। जनार्दनम जनानंदन जानकी वल्लभम जयम प्रणमाम सदा सत्यनारायण मतः परम दुर्ग में लिखने घोड़े शत्रु भी परिपीरते विमलापत्सु दुष्टे खु संभालने खोपी यद भयम नामान संकीर्त्य नहि कहै छथिन नहि। राजीव सत्यनारायण ओ कनि लाइन के व्यवस्था करक ना, लाइन कटि गेलै। कामदम प्रभु लीलिया च। आइ भगवानक पूजा यऽ, पूजा भऽ रहल यऽ। ई दोस्ती भगवानक पूजा यऽ, पूजा अथी यऽ, लाइने कटि गेलै। ई रोड के व्यवस्था नहि केने छी। अरे एते टाइमे नहि बचलै, इम्हर लागि गेलै। आबि जाए कनि, देखा लाइट कनि दियाबऽ। जानकी वल्लभम जयम सदा सत्यनारायण। शिव नारायण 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 परिपीरते विद्यापत्सु दुष्टेषु तथा नेखपि जन्भयं नामान् एतान् संकीर्त्य दीक्षितं फलमाकुर्यात् सत्यनारायणं देवं वन्देऽहं कामदं प्रभुं लीलया च तदं विश्वं येन तस्मै नमो नमः। एक ओम भगवते श्री सत्यनारायणाय नमः। एक बेर और लिअ, लिअ। छोटा हमर गमछा कतौ है? अमोघं पुण्डरीकाक्षं नृसिंहं दैत्यसूदनं। वरदायिसं वरदायकं वरदायकं गुणत्रयं गुणातीतं गोविन्दं गरुडध्वजं जनार्दनं जनानन्दं जानकी वल्लभं शिव जयं प्रणमामि सदा सत्यनारायण मतः परं शिव नारायण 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 यद्भयं नामानि एतानि संकृत्य ईप्सितं फलमापुनीयात् सत्यनारायणं देवं वन्देऽहं कामदं प्रभुं लीलया च तदं विश्वम्।